त्वपूर्णवकलाय कोमलम् त्वद्वपूर्णवकलाय कोमलम् प्रेमदोहनमशेषमोहनम् प्रेमदोहनमशेषमोहनम् ब्रह्मतत्त्वपरचिन्मुदात्मकम् वीक्षसं मुमुहुरन्वहं स्त्रियः त्वद्वपूर्णवकलाय कोमलम् प्रेमदोहनमशेषमोहनम् ब्रह्मतत्त्वपरचिन्मुदात्मकम् वीक्षसं मुमुहुरन्वहं स्त्रियः त्वद्वपूर्णवकलाय कोमलम् प्रेमदोहनमशेषमोहनम् ब्रह्मतत्त्वपरचिन्मुदात्मकम् वीक्षसं मुमुहुरन्वहं स्त्रियः मन्मथोन्मथितमानसाक्रमात् तद्विलोकनरतास्ततस्ततः गोपिकास्तवन से हि रे हरे काननोपगतिमप्यहर्मुखे मन्मथोन्मथितमानसाक्रमात् तद्विलोकनरतास्ततस्ततः गोपिकास्तवन से हि रे हरे काननोपगतिमप्यहर्मुखे मन्मथोन्मथितमानसाक्रमात् तद्विलोकनरतास्ततस्ततः गोपिकास्तवन से हि रे हरे काननोपगतिमप्यहर्मुखे निर्गते भवति दत्तदृष्टयः त्वद्गतेन मनसा मृगे क्षणाः वेणुनादमुपकर्ण
कर्ण्यदूरतः वेणुनादमुपकर्ण्यदूरतः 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 त्वद्विलासकथयाभिरेमिरे निर्गते भवति दत्तदृष्टयः त्वद्गतेन मनसा मृगे क्षणाः वेणुनादमुपकर्ण्यदूरतः त्वद्विलासकथयाभिरेमिरे निर्गते भवति दत्तदृष्टयः त्वद्गतेन मनसा मृगे क्षणाः वेणुनादमुपकर्ण्यदूरतः त्वद्विलासकथयाभिरेमिरे काननान्तमितवान् भवानपि स्निग्धपादपतले मनोरमे व्यत्यया कलितपादमास्थितः प्रत्यपूरयत वेणुनालिका काननान्तमितवान् भवानपि स्निग्धपादपतले मनोरमे व्यत्यया कलितपादमास्थितः प्रत्यपूरयत वेणुनालिका काननान्तमितवान्भवानपि स्निग्धपादपतले मनोरमे व्यत्यया कलितपादमास्थितः प्रत्यपूरयत वेणुनालिका मारबाणधुतखेचरीकुलम् निर्विकार पशुपक्षिमण्डलम् द्रावणं च दृशदामपि प्रभो तावकं व्यजनि वेणुकूजितम् मारबाणधुतखेचरीकुलम् निर्विकार पशुपक्षिमण्डलम् द्रावणं च दृशदामपि प्रभो तावकं व्यजनि वेणुकूजितम्
पूजितम् कावकम् यजनि वेणु पूजितम् मारवाणदुत केचरी कुलम् निर्विकार पशु पक्षि मण्डलम् द्रावणम् च दृशधामपि प्रभो कावकम् यजनि वेणु पूजितम् वेणुरन्ध्रतरलाङ्गुलीदलम् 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 कालसञ्चलित पाद पल्लवम् कालसञ्चलित पाद पल्लवम् कालसञ्चलित पाद पल्लवम् कालसञ्चलित पाद पल्लवम् तस्थितं तव परोक्षमप्यहो तस्थितं तव परोक्षमप्यहो तस्थितं तव परोक्षमप्यहो तस्थितं तव परोक्षमप्यहो संविचिन्त्य मुहुरं रजङ्गनाः संविचिन्त्य मुहुरोर्रजाङ्गनाः संविचिन्त्य मुहुरोर्रजाङ्गनाः संविचिन्त्य मुहुरोर्रजाङ्गनाः वेणुरन्धतरलाङ्गुलीदलम् वेणुरन्धतरलाङ्गुलीदलम् कालसञ्चलित पाद पल्लवम् कालसञ्चलित पाद पल्लवम् तस्थितं तव परोक्षमप्यहो तस्थितं तव परोक्षमप्यहो संविचिन्त्य मुमुहुर्रजाङ्गनाः संविचिन्त्य मुमुहुर्रजाङ्गनाः वेणुरन्ध्रतरलाङ्गुलीदलम् कालसञ्चलित पाद पल्लवम् तस्थितं तव परोक्षमप्यहो संविचिन्त्य मुमुहुर्रजाङ्गनाः निर्विशङ्क भवदङ्गदर्शिनीः निर्विशङ्क भवदङ्गदर्शिनीः निर्विशङ्क भवदङ्गदर्शिनीः निर्विशङ्क भवदङ्गदर्शिनीः खेचरी खगमृगान् पशूनपि खेचरी खगमृगान् पशूनपि खेचरी खगमृगान् पशूनपि खेचरी खगमृगान् पशूनपि त्वत्पद प्रणयिकाननम् च ताः त्वत्पद प्रणयिकाननम् च ताः त्वत्पद प्रणयिकाननम् च ताः त्वत्पद प्रणयिकाननम् च ताः धन्यधन्यमिति नन्वमानयन् धन्यधन्यमिति नन्वमानयन् धन्यधन्यमिति नन्वमानयन् धन्यधन्यमिति नन्वमानयन् निर्विशङ्क भवदङ्गदर्शिनीः निर्विशङ्क भवदङ्गदर्शिनीः खेचरी खगमृगान् पशूनपि खेचरी खगमृगान् पशूनपि त्वत्पद प्रणयिकाननम् च ताः त्वत्पद प्रणयिकाननम् च ताः धन्यधन्यमिति नन्वमानयन् धन्यधन्यमिति नन्वमानयन् निर्विशङ्क भवदङ्गदर्शिनीः केचरी खगमृगान् पशूनपि त्वत्पद प्रणयिकाननम् च ताः धन्यधन्यमिति नन्वमानयन् आपिबेयमधरामृतम् कदा आपिबेयमधरामृतम् कदा आपिबेयमधरामृतम् कदा आपिबेयमधरामृतम् कदा वेणुभुक्तरसशेषमेकदा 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 दूरतोऽवत कृतं दुराशयेति दूरतोऽवत कृतं दुराशयेति
दूरतो बत कृतं दुराशयेति आकुला मुहुरिमा समामुहन् आकुला मुहुरिमा समामुहन् आपिबेयमधरामृतं कदा वेणुभुक्तरसशेषमेकदा दूरतो बत कृतं दुराशयेति आकुला मुहुरिमा समामुहन् आपिबेयमधरामृतं कदा वेणुभुक्तरसशेषमेकदा दूरतो बत कृतं दुराशयेति आकुला मुहुरिमा समामुहन् प्रत्यहं च पुनरित्थमङ्गनाः प्रत्यहं च पुनरित्थमङ्गनाः चित्तयो निजनितादनुग्रहात् बद्धरागविवशास्त्वयि प्रभो नित्यमापुरिह कृत्य मूढताम् प्रत्यहं च पुनरित्थमङ्गनाः चित्तयो निजनितादनुग्रहात् बद्धरागविवशास्त्वयि प्रभो नित्यमापुरिह कृत्य मूढताम् प्रत्यहं च पुनरित्थमङ्गनाः चित्तयो निजनितादनुग्रहात् बद्धरागविवशास्त्वयि प्रभो नित्यमापुरिह कृत्य मूढताम् रागस्तावज्जायते हि स्वभावात् मोक्षोपायो यत्न तस्यान्न वा स्यात् भाग्यं भाग्यं पाहि मां मारुतेश भाग्यं भाग्यं पाहि मां मारुतेश भाग्यं भाग्यं पाहि मां मारुतेश